नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं गद्यकाव्यस्य विषये आलोचनां कुर्मः। सर्वादौ अद्य गद्यकाव्यस्य प्रथमभागे गद्यकाव्यस्य परिचयविषये एव जानीमः। तर्हि आयान्तु विषयारम्भं कुर्मः। गद्यते अनेन इति गद्यं गदव्यक्तायां वाचि इत्यस्माद् धातोः यत् प्रत्यये गद्यम् इति रूपं भवति। गद्यस्य लक्षणविषये काव्यादर्शग्रन्थे दण्डी कविः कथयति। आपादपदसन्तानो गद्यम् इत्युक्ते यत्र वृत्तानाम् अपेक्षा नास्ति तदेव गद्यम्। गद्यस्य अनेकाः परिभाषाः भवन्ति। तर्हि इदानीं तासां परिभाषाणां विषये जानीमः। भाषायाः प्राकृतिकस्वरूपं गद्यम् उच्यते। अनियतवर्णावसानं गद्यं, क्वचित् लयात्मकं गद्यम्, विलासजन्याभाव गद्यम्। गद्यस्य लयात्मकस्य उदाहरणं भवति यथा कार्यं निश्चितमासमाप्य मुदितौ देवौ गृहं जग्मतुः। गद्यस्य लयात्मकस्य उदाहरणम् अस्माभिः इदानीं ज्ञातम्। गद्यस्य इतोपि परिभाषाः भवन्ति यथा पदानाम् अन्वयाभावः सम्बन्धं गद्यम्। यत्र भाषायाः स्वाभाविकी गतिः तद्गद्यम्। श्रमरहितं गद्यम्। गद्यं स्वयं सिद्धं भवति। गद्यात् पद्यस्य उत्पत्तिः जायते। गद्यसाहित्यस्य प्रारम्भिकरूपं भाषित भाषायाम् एव आसीत्। ओजोभूयिष्ठं गद्यं भवति। गद्यसाहित्यस्य कृत्रिमरूपं बाणभट्टेन आरब्धम्। गद्यसाहित्यस्य स्वाभाविकरूपं सुबन्धुना आरब्धम्। गद्यसाहित्यस्य स्वाभाविकरूपं सुबन्धुः समुद्रगुप्तस्य शासनकाले एव आरब्धवान् आसीत् इति कृष्णचरितग्रन्थात् प्रतीयते। बिन्दुसारः वासवदत्ता इति गद्यकाव्यं पठितुं ज्ञातुम् असमर्थः आसीत्। अतः तादृशं ग्रन्थं सरलं कर्तुं सः सुबन्धुम् अप्रार्थयत्। गद्यकाव्यस्य वासवदत्तायाः सरलाय अयं बिन्दुसारः गद्यकाव्यकारं सुबन्धुम् एव प्रार्थनां कृतवान्। गद्यकाव्यस्य प्रथमां परम्पराम् अयं सुबन्धुः एव आरब्धवान्।
शुबंधुना प्रारब्धा गद्यकाव्य परंपरा इदानीम अपि सर्वत्र प्रतिपालिता प्रवर्तिता वर्तते। शुबंधुना प्रारब्धा गद्यकाव्य परंपरा एतैः सर्वैः गद्यकाव्यकारैः एव परिपालिताः ते भवन्ति यथा। नंबर 1 आढ्यराजः, नंबर 2 हरिश्चंद्रः, नंबर 3 गुणाढ्यः, नंबर 4 वाणभट्टः, नंबर 5 दंडी, नंबर 6 धनपालः, नंबर 7 वादिभ सिंहः, नंबर 8 अगस्त्यः, नंबर 9 वामनभट्टः, नंबर 10 अनंतः, नंबर 11 अंबिकादत्त व्यासः, नंबर 12 विश्वेश्वरः, नंबर 13 क्षमारावः, नंबर 14 रामशरणादयः। तर्हि इमे एव सर्वे त्रयोदश गद्यकाव्यकाराः तस्य सुबन्धोः गद्यकाव्य परंपरां पालनम् अकुर्वन्। गद्यकाव्यं कस्मात् कालात् आरब्धा इत्युक्ते 2500 विक्रमार्कदेव कालात् आरब्धा आसीत्। नाम विक्रम संवत्सर कालात् आरब्धा आसीत् इति अर्थः। गद्यकाव्यस्य द्वौ भेदौ भवतः, यथा कथा आख्यायिका इति। कविकल्पित वस्तु पात्रादि विषया या सा कथा भवति, यथा बृहत् कथा। आख्यायिका इत्युक्ते ऐतिहासिक विषय वस्तु यत्र उक्तम् अस्ति सा आख्यायिका। इयं या कथा अस्ति सा च कथा कैः कथ्यते इत्युक्ते नायकेन अथवा अन्य पात्र विशेषैर्वा कथ्यते। आख्यायिका स्वयमेव नायकेन उच्यते। आख्यायिका उच्छ्वासेषु विभक्ता भवति, यथा दशकुमारचरितम्। आख्यायिकायां वक्त्र अपरवक्त्र वृत्त पद्यानि भवन्ति। वक्त्र अपरवक्त्र वृत्तपद्यानि कथायाम् अपि नैव भवन्ति। कथायां के विषयाः वर्ण्यन्ते इत्युक्ते कन्याहरण, संग्राम, विप्रलम्भ, सूर्योदय, चंद्रोदय प्रभृतयः वर्ण्य विषयाः कथायां भवन्ति। आख्यायिकायां कन्याहरण, संग्राम, विप्रलम्भ, सूर्योदय, चंद्रोदय इत्यादय विषयाः नैव भवन्ति। कथा आख्यायिकयोः भेद विषये काव्यादर्श ग्रंथे दंडी कथयति। कथा आख्यायिकयोः नैव तथा महत्व भेदः संभवति। ते ही
गद्यकाव्यस्य द्वे संज्ञे भवतः अमरकोशकारः कथाविषये कथयति प्रबन्धकल्पना कथा। यथा कथाविषये अमरकोशकारः उक्तवान् तथैव आख्यायिकायाः विषये अमरकोशकारः अमरसिंहः कथयति। आख्यायिकोपलब्धार्थाः प्रबन्धकल्पना कथा। तर्हि अद्य केवलं गद्यकाव्यस्य परिचयविषये वयम् अल्पं ज्ञातवन्तः। श्वः गद्यकाव्यकाराणां तेषां कृतीनां विषये वयम् आलोचनां करिष्यामः। अस्मात् सर्वेभ्यः धन्यवादाः। नमो नमः।